ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। ॐ अरुणाचलेश्वराय नमः। पुष्पवान् पुष्पवान् प्रजावान् पशुवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरोपामपामायतनो आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आवो वै संवत्सरस्यायतनो आयतनवान् भवति। य एवं वेद योऽब्जिनाभं प्रतिष्ठितां वेद प्रत्ये प्रतिष्ठति। ध्यायन्ति योगिनः कामतं मोक्षतं चैव। ओङ्काराय नमो नमः। नमन्ति ऋषभो यस्य नमन्त्यस्पर्शाङ्गणाः। देवेशं नकाराय नमो नमः। महादेवं महात्मानं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं योगादिभिरगारकं शिवमेव पदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी गन्धमूष्णं भावे शक्तिधरं देवं पाकाराय नमो नमः। यत्र यत्र श्रीगो देवः सर्वव्यापि महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। शरं शरणिदं स्तोत्रं यत्पदे सुधिरन्दिरो योगमाप्नोति शिवेन गणबोधते। शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा आत्मनत्वमेव निरन्तरम्। ॐ व्यासदक्षिणे अनाचर्यसमन्विते प्रवृत्तिसुरगिक्षोत्र छायाछन्दे बहिस्थिते राजधर्मवदीयाने सर्वप्रभवे शिवाय ईशानमूर्ताय तत्पुरुषभद्राय अघोरहृदयाय वामदेवगुह्याय सद्योजातमूर्तये ॐ नमो नमः। गुह्यादिगुह्याय गोत्रे अनिलनाय सर्वविद्याधिपाय सर्वयोगाधिगताय योगीरूपाय परमेश्वरपदाय अचेतनाचेतन गोविन्द गोविन्दे याविन् याविन्दे अरोविन्द रोविन्दे मनम पिडमे देदशेषः ज्योतिर्ज्योतिः रूपे अरग्ने अरूपे अवश्म्यानागे नाना तू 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 ओम्भोः ओम्भोः स्वागे भो भवे स्वस्वरुभ पदे मुञ्च मुञ्च गमद गमद भव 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 श्रोभो सुखप्रद सर्वसान्निध्यकर ब्रह्म विष्णु रुद्रपद अनशिता अनशिता संस्थिता संस्थित पुरस्थित पुरस्थित साक्षि साक्षिण्ये गुरुतुरु रंग वरंग लिंग लिंग ज्ञान ज्ञान सप्त सप्त सूक्ष्म सूक्ष्म शिव सर्व सर्वतः ओम नमो नमः। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आवो वै संवत्सरस्यायतनो आयतनवान् भवति। य एवं वेद योऽक्षिणाभं प्रतिष्ठितां वेद प्रत्ये प्रतिष्ठति। राजाय प्रजज्ञधारिणे नमो वयं वै शवनाय। ध्यायन्ति योगिनः कामतं मोक्षतं चैव। ओङ्काराय नमो नमः। नमन्ति ऋषभो यस्य नमन्त्यस्पर्शाङ्गणाः। देवेशं नकाराय नमो नमः। महादेवं महात्मानं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं योगादिभिरगारकं शिवमेव पदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी गन्धमूष्णं भावे शक्तिधरं देवं पाकाराय नमो नमः। यत्र यत्र श्रीगो देवः सर्वव्यापि महेश्वरः। यो गुरुः सर्वदेवानां यकाराय नमो नमः। शरं शरणिदं स्तोत्रं यत्पदे सुधिरन्निदो योगमाप्नोति शिवेन गतभोजते। शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा आत्मनत्वमेव निरन्तरम्। ॐ दक्षिणे अनाचर्य समन्विते प्रवृत्तिसुरगिक्षोत्र छायाछन्दे बहिस्थिते राजधर्मवजीगामे। महानुभावाय महेश्वराय। மலையாருக்கு அண்ணா மலையாருக்கு. பேரன்பும் பெரும் கருணைக்கும் உரிய அடியார் பெருமக்களின் பொன்னார் राजा भवते ब्रह्मदेवाय विद्महे वाग्विदुक्ताय धीमहि तन्नः शिवः प्रचोदयात्। रुद्राय शिवाजिताय महानुभावाय महेश्वराय। முருகப் பெருமானை சரணடைந்து நினைத்தாலே முக்தி தரும் ஸ்தலமாகிய திருவண்ணாமலையில் வல்லாள மகராஜன் கட்டிய ஞான கோபுரத்தில் தன் உயிரை மாய்த்திட மேலே ஏறி அங்கிருந்து எப்படி என் வாழ்வு முடிந்தாலும் கலங்க மாட்டேன் முருகா, நீயே கதி என்று முருகா என்று இந்த கோபுரத்தின் ॐ உச்சியில் अरुणाचलेश्वराय नमः। ॐ अरुणाचले।